शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। षष्ठाध्यायः आरब्धः गतकक्षायां। षष्ठाध्यायस्य प्रथमश्लोकः अपि अस्माभिः दृष्टः, व्याख्या अपि विस्तरेण कृता। तत्र प्रथमाध्यायस्य प्रथमश्लोकः किमासीत्? अनाश्रितः कर्मफलं कार्यं कर्म करोति यः, स सन्न्यासी च योगी च न निरग्न न चाक्रियः इति। अत्र यः कश्चित् उत्तमः कर्मयोगी भवति सः सन्न्यासितुल्यः, एवमेव सन्न्यासिवत् प्रशंसनीयः। एवमेव यः सङ्कल्प सन्न्यासी भवति, यः कार्यं कर्म करोति कर्मयोगी भवति स योगितुल्यः इत्यपि। कथं योगितुल्यः, कथं सन्न्यासितुल्यः, कथं तयोर्मध्ये साम्यम् इति अस्माभिः दृष्टः। तयोर्मध्ये साम्यं किम्? कर्म सन्न्यासी कर्माणि त्यजति, परन्तु कर्मयोगी कर्मफलं त्यजति। अत्र त्यागः इति सामान्यधर्मः वर्तते। एवमेव योगी किं करोति? योगिनः चित्तसमाधानं, योगी इत्युक्ते चित्तस्य चित्तवृत्तिनिरोधः एव योगः खलु, चित्तवृत्तीनां चित्तस्य समाधानं वर्तते। एवमेव अत्र कर्मयोगिनः विषये अपि किं भवति? कर्मयोगिनः मनसि कर्मफलविषये आकाङ्क्षा यद्वर्तते, आकाङ्क्षा अपि न भवति। कर्मफलविषये सङ्कल्पः अपि न भवति, सङ्कल्पः भवति चेत् चित्तस्य विक्षेपः भवति। एवं चित्तस्य विक्षेपराहित्यम् अत्र सामान्यधर्मः। चित्तस्य विक्षेपरा चित्तविक्षेप अभावः यथा योगिषु दृश्यते, स एव चित्तविक्षेप अभावः अत्र कर्मयोगिविषये अपि दृश्यते इति साम्य समानधर्मः दृश्यते। अतः स सन्न्यासी च योगी च इति श्रीकृष्णः तत्र कर्मयोगिनं स्तौति इत्युक्ते प्रशंसां करोति। यद्यपि परमार्थसन्न्यासी उत्कृष्टः एव, कर्मयोगिनः अपेक्षया उत्कृष्टः एव, परन्तु कृष्णः स्तुतिं करोति। कस्मात् कारणात् इत्युक्ते अर्जुनः कर्मणि नियोक्तव्यः इति। कर्मणि यदि अर्जुनः कर्माणि त्यजति चेत् तत्र भारतमहाभारतसङ्ग्रामः एव न भवति, धर्मस्य प्रतिष्ठापनं न भवति। कृष्णस्य उद्देशः धर्मस्य प्रतिष्ठापनं। धर्मस्य प्रतिष्ठापनं कथं भवति? यदा यः कश्चित् कर्मयोगी कर्माणि करोति अथवा ज्ञानी भवेत् भूत्वा अपि कर्माणि करोति, यथा यथा श्रीरामः करोति रामायणे, यथा अत्रापि श्रीकृष्णः करोति। एवमेव ज्ञानी भूत्वा अपि असङ्गबुद्ध्या अथवा उदासीनो भूत्वा कर्माणि कर्तुं शक्नोति, अथवा कर्मयोगी भूत्वा कर्माणि कर्तुं शक्नोति। कथं वा कर्माणि करणीयानि एव, यानि कर्माणि समाजस्य श्रेयसे सङ्घस्य श्रेयसे यानि कर्माणि करणीयानि तानि कर्तव्यानि एव इति प्रथमश्लोके तत्र विषयः। द्वितीयश्लोकः अपि पूर्वस्मिन् श्लोके यदुक्तं तदेव किञ्चिदिव विस्तरेण वदति। कथं तुलना, तयोर्मध्ये तुलना कीदृशी इति, कथं तुलना इति द्वितीयश्लोकः वदति। इदानीं द्वितीयश्लोकं शृणुमः। श्रीनिवास कृपया श्रावयतु। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। अत्र पदविभागं पश्यामः। यं सन्न्यासम् इति प्राहुः, सन्न्यासम् इति प्राहुः योगं तं विद्धि पाण्डव न हि असन्न्यस्तसङ्कल्पः इति एकमेव पदम्। असन्न्यस्तसङ्कल्पः योगी भवति कश्चन इति, कः च न कश्चन, कश्चन कः चन चन प्रत्ययः। एवं किम् अत्र अन्वयः कः? हे पाण्डव इति सम्बोधनं। हे पाण्डव, यं सन्न्यासम् इति
जनाः प्रभुः अथवा जनाः इत्युक्ते न तु सामान्यजनाः अपि अपि तु पण्डिताः यं सन्यासम् इति पण्डिताः प्राहुः प्राहुः इत्युक्ते वदन्ति वच वच धातोः प्रा वच वच अथवा ब्रूहि इति वर्तते खलु तस्य लट् प्रयोगः प्राहुः प्राहुः इत्युक्ते वदन्ति यं सन्यासि सन्यासम् इति प्राज्ञाः वदन्ति अथवा पण्डिताः वदन्ति तं योगम् इति जानीहि विद्धि इत्युक्ते जानीहि तमेव योगं यत् सन्यासम् इति परमार्थसन्यास अत्र अत्र सन्यास इत्युक्ते परमार्थसन्यासः परमार्थसन्यासः अयम् अयम् इति पण्डिताः यम् उद्दिश्य वदन्ति स एव योगः स एव योगः इति अत्र इक्वेशन् भवति इक्वेशन् इत्युक्ते साम्यं यं परमार्थसन्यासः इति सन्यासम् इति पण्डिताः वदन्ति तमेव योगम् इति जानीहि इति विद्धि इति अत्र अन्वयः एवमेव द्वितीयं वाक्यं किं न हि असन्न्यस्तसङ्कल्पः यस्य सङ्कल्पाः न सन्न्यस्ताः यस्य साधकस्य सङ्कल्पाः न सन्न्यस्ताः सङ्कल्पाः न त्यक्ताः सः कदापि योगी न भवति असन्न्यस्तसङ्कल्पः योगी असन्न्यस्तसङ्कल्पः कश्चन हुयवर् असन्न्यस्तसङ्कल्पः हुयव कश्चन योगी न भवति इति द्वितीयवाक्यस्य अन्वयः इदानीं पश्यामः सन्यास शब्दस्य अर्थः कः योगशब्दस्य अर्थः कः असन्न्यस्तसङ्कल्पशब्दस्य अर्थः कः इति इदानीं पश्यामः इदानीं द्रक्ष्यामः यं सन्यासम् इति प्राहुः सन्यासम् इत्युक्ते अत्र सन्यासशब्देन परमार्थसन्यासः सूच्यते न तु विविदिषा सन्यासः अपि तु विद्वत्सन्यासः अत्र सूच्यते सन्यासमिति पण्डिताः वदन्ति सन्यासविषये किं परमार्थसन्यासविषये कर्मणां त्यागः वर्तते कर्मफल न केवलं कर्मफलस्य त्यागः परन्तु कर्मणां त्यागः एव त्यागः वर्तते एवमेव तत्र चित्तस्य समाधानं वर्तते तूष्णीं कर्माणि न त्यक्तानि परन्तु चित्तस्य समाधानं वर्तते परमार्थदर्शनेन अथवा परमात्मदर्शनेन आत्माभिन्नतया दर्शनेन अहमेव तत् परमात्मतत्त्वम् इति ज्ञानेन यत् सर्वं विश्वं सर्वं दृश्यमानं जगत् एतत् सर्वं मिथ्या इति यः कश्चित् जानाति सः सन्यासी परमार्थसन्यासी भवति अत्र किमुक्तं यं परमा अत्रापि स्तुतिः एव अत्रापि यथा प्रथमश्लोके तुलना स्तुतिरूपेण गौणवृत्त्या इति उक्तं गौणप्रयोगः इति वदन्ति मुख्यार्थः गौणार्थः इति वयं जानीमः एव मुख्यार्थः इत्युक्ते गङ्गायां घोषः गङ्गाघोषः इत्युक्ते ग्रामः इति स्वीकुर्वन्तु गङ्गायां ग्रामः इत्युक्ते किं गङ्गानद्यामेव ग्रामः इति न गङ्गानद्याः अत्यन्तं निकटे वर्तते इति कारणात् वयं गङ्गायां ग्रामः अथवा गङ्गायां घोषः घोषः इत्युक्ते कुग्रामः इति एवं गङ्गायां घोषः इति मुख्यार्थं स्वीकुर्मः चेत् किं भवति गङ्गानद्यामेव गङ्गानद्याम् एव ग्रामः वर्तते इति वर्तते इति भवति परन्तु गङ्गानद्यां ग्रामं स्थातुं न शक्नोति अतः गङ्गानद्याः अत्यन्तनिकटे एव वर्तते चेत् नद्याम् एव वर्तते इति एवं गौणप्रयोगः इति वदन्ति गौणवृत्ति मुख्यवृत्ति गौणवृत्ति गौणवृत्ति मीन्स् सेकेण्डरि सेन्स् अरे फिगरेटिव् सेन्स् इति एवं गौणवृत्त्या एव अत्र अस्मिन् श्लोके अपि यथा प्रथमश्लोके कर्मयोगस्य स्तुतिः आसीत् अस्मिन् श्लोके अपि कर्मयोगस्य स्तुतिः एव दृश्यते यं सन्न्यासमिति प्राहुः तं योगं विद्धि योगं योगशब्देन किं कर्मयोगः कर्मयोगः उत्तमः कर्मयोगः उत्तमरूपेण अनुष्ठितः कर्मयोगः न तु अश्रद्धया अनुष्ठितः कर्मयोगः अपि तु श्रद्धया अनुष्ठितः कर्मयोगः यत्र कर्मफलतृष्णापि नास्ति न केवलं कर्मफलं सिद्धान्तरूपेण त्यक्तं परन्तु कर्मफलविषये आसक्तिः वा कर्मफलविषये कल्पना वा कर्मफलविषये शोभनाध्यासः अथवा समीचीनत्वबुद्धिः वा न वर्तन्ते कर्मफलविषये सङ्कल्पाः एव न भवन्ति विक्षेपाः न भवन्ति सङ्कल्पाः भवन्ति चेत् विक्षेपः भवति सङ्कल्पराहित्यम् अत्र सूचितम् योगं तं विद्धि विद्धि इत्युक्ते
जानीहि त्वं जानीहि हे पांडव। एवमेव असन्न्यस्तसङ्कल्पः इति किं समासः बहुव्रीहि समासः कथं न सन्न्यस्तः सङ्कल्पः येन सः इति सन्न्यस्तसङ्कल्पः इत्युक्ते सन्न्यस्ताः सङ्कल्पाः येन सः अथवा सन्न्यस्तः सङ्कल्पः येन सः सन्न्यस्तसङ्कल्पः। असन्न्यस्तसङ्कल्पः इत्युक्ते न सन्न्यस्तः सङ्कल्पः येन असन्न्यस्तसङ्कल्पः। तादृशः मनुष्यः न हि कदापि हि इत्युक्ते यस्मात् न हि यस्मात् असन्न्यस्तसङ्कल्पः यस्य फलविषये सङ्कल्पः सम्पूर्णतया सन्न्यस्तः त्यक्तः स सन्न्यस्तसङ्कल्पः। योगी यः सन्न्यस्तसङ्कल्पः न भवति तादृशः मनुष्यः योगी कदापि न भवति न कदापि कश्चन कदापि योगी न भवति इति। योगी इत्युक्ते चित्तसमाधानवान् यस्य चित्तसमाधानं वर्तते योगी योगः इत्युक्ते चित्तवृत्तिनिरोधः एव चित्तसमाधानं यः प्राप्तवान् सः एव योगी। एवं योगी न भवति चित्तवृत्तीनां निरोधः न कृतः अनेन केन असन्न्यस्तसङ्कल्पः यः कश्चित् भवति तेन चित्तविक्षेप तस्य मनसि चित्तविक्षेपाः सन्ति एव अत एव योगी इति न वक्तुं शक्नुमः इति अत्र अर्थः इति अत्र अर्थः। सङ्कल्पानां कारणात् एव चित्तविक्षेपः भवति खलु। सङ्कल्पः इत्युक्ते सङ्कल्पनं सम्यक् कल्पनं समीचीनत्वबुद्धिः इत्यपि वदन्ति। ओ इदं समीचीनम् इदं समीचीनम् इदं मया प्राप्तव्यम् इदं मया भोक्तव्यम् इदं मया अनुभोक्तव्यम् इत्येवं रूपेण अस्माकं मनसि कल्पनाः भवन्ति। अस्माकं मनसि समीचीन कस्मिंश्चित् विषये इन्द्रियार्थविषये कस्मिंश्चित् इन्द्रियार्थविषये अस्माकं मनसि कल्पना भवति तादृशी कल्पना एव चित्तविक्षेपस्य कारणं भवति। अत्र असन्न्य यदि मनुष्यः सन्न्यस्तसङ्कल्पः भवति चेत् तस्य मनसि चित्तविक्षेपाः न भवन्ति। अत्र यदा श्रीकृष्णः किं वदति यस्य सङ्कल्पाः यस्य मनसि सङ्कल्पाः अनु अनु अनुवर्तन्ते सः कदापि योगी न भवति इति श्रीकृष्णः वदति। अत्र श्लोकद्वयेन किं ज्ञातं श्लोकद्वयेन कर्मयोगस्य प्रशंसा कृता कर्मयोगः अवश्यं करणीयं करणीयः इति अत्र विषयः। ध्यानयोगस्य साधनं कर्मयोगः। यदि मनुष्यः साधनमार्गे स्थितः साधनमार्गे इत्युक्ते मोक्षमार्गे स्थितः मोक्षं तस्य परमं लक्ष्यं मोक्ष एव परमं लक्ष्यं प्राप्तुं मध्ये सोपानानि सन्ति। प्रथमं सोपानं कर्मयोगः इति कर्मयोगेन एव चित्तशुद्धिः प्राप्यते। चित्तशुद्धेः प्राप्त्यनन्तरमेव सः ध्यानयोगे स्थातुं शक्नोति स्थातुं तत्र योग्यो भवति। ध्यानयोगः इत्युक्ते श्रवण मनन निधिध्यासनादीनि कृत्वा तेषां विषये मननम् आत्मचिन्तनं करणीयम् आत्मचिन्तनं आत्मविषये अर्थात् आत्मविचारः करणीयः। आत्मविचारः इत्युक्ते ध्यानमेव ध्येयी धातोः अर्थः कः ध्येयी धातोः अर्थः चिन्तायां ध्येयी चिन्तायाम् इति। एवम् अत्र ध्यानयोगस्य साधनं भवति कर्मयोगः इति अत्र उक्तम्। एतावत्पर्यन्तं ध्यानयोगस्य साधनं कर्मयोगः भवति इत्युक्तं। ध्यानयोगः ज्ञानमार्गे किं भवति ज्ञाननिष्ठायां किं भवति ज्ञानावस्थायां कर्माणि भवन्ति वा न वा कर्माणि केषुचित् भवन्ति केषुचित् न भवन्ति। पूर्वाध्यायेषु एकं श्लोकम् एकः उत्तमश्लोकः दृष्टः अस्माभिः सप्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा असक्तः चिकीर्षुर्लोकसङ्ग्रहमिति। विद्वान् इत्युक्ते आत्मज्ञानी अपि लोकसङ्ग्रहम् इच्छन् यो लोकसङ्ग्रहं चिकीर्षुः कर्माणि कर्तुं शक्नोति यदि तस्य प्रारब्धकर्मवशात् एवं करणीयम् अस्ति चेत् यथा रामः जनकः अश्वपतिः इत्यादयः सर्वे राजानः कर्माणि अकुर्वन् एवमेव ज्ञानी अपि लोकसङ्ग्रहार्थं कर्माणि कर्तुं शक्नोति अथवा त्यक्तुं शक्नोति। तत्र कर्तव्यता इति नास्ति कर्तव्यता इत्युक्ते हेस् टु बि डन् इति नास्ति। यदि प्रारब्धकर्मवशात् कर्माणि करणीयानि चेत् प्रारब्धकर्म अन्तपर्यन्तं कर्माणि करोति एव। एवम् अस्माभिः अत्र
अवगन्तव्यं कर्माणि सम्पूर्णतया त्यजति ज्ञानी भूत्वा कर्माणि अवश्यं त्यक्तव्यानि इति न अवश्यं त्यक्तव्यानि इति न कर्तव्यानि इत्यपि न कर्तव्यता अपि नास्ति त्यक्तव्यता इत्यपि नास्ति ज्ञानिनः विषये कर्मणां कर्तव्यता कर्तव्यता इत्यपि नास्ति त्यक्तव्यता त्यक्तव्यता इति अस्ति वा प्रायः साधुशब्दः एव त्यक्तव्यता इत्यपि नास्ति न भवति एवं प्रारब्धकर्मवशात् सः कर्माणि करोति इति अत्र ज्ञातव्यं सो श्लोकार्थः अवगतः इति मन्ये असन्न्यस्तसङ्कल्पः यस्य मम उत्तमः कर्मयोगी सन्न्यासितुल्यः इति सम्पूर्ण अर्थः किं अत्र सारांशः कः इत्युक्ते उत्तमः योगी सन्न्यासितुल्यः एव उत्तमः कर्मयोगी सन्न्यासितुल्य तुल्य एव अत एव अर्जुनेन कर्माणि कर्तव्यानि करणीयानि अस्माभिरपि अर्जुनसदृशानाम् अथवा अर्जुनसदृशैः अस्माभिः सर्वैरपि कर्माणि करणीयानि एव इति अत्र विषयः अनन्तरं श्लोकं पश्यामः अत्र श्रीनिवासः कृपया पठतु तथैव आचार्य आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते अत्र पदविभागः एवमस्ति आरुरुक्षोः मुनेः योगं कर्म कारणम् उच्यते योगारूढस्य तु तस्य एव शमः कारणम् उच्यते तत्रापि वाक्यद्वयं वर्तते प्रथमं वाक्यम् एवमस्ति योगम् आरुरुक्षोः मुनेः कर्म कारणम् उच्यते इति प्रथमं वाक्यम् योगम् आरुरुक्षोः मुनेः किं योगम् अत्र कर्मयोगस्य कश्चित् अनुष्ठाता वर्तते सः किम् आरोढुम् इच्छति आरुरुक्षुः इति शब्दं प्रथमं पश्यामः आरोहणम् इति वयं जानीमः आरोहणम् अवरोहणम् आरोहणम् इत्युक्ते वृक्षम् आरोहति एवमेव वृक्षस्य आरोहणं करोति अथवा वृक्षम् आरोहति अथवा पर्वतम् आरोहति आरोहणम् अवरोहणम् इत्युक्ते कमिङ्ग् डौन् आरोढुम् इच्छा आरुरुक्ष इति आरोढुम् इच्छा आरुरुक्ष इति सन्नन्तप्रत्ययः तस्य आरुरुक्ष यस्य अस्ति सः आरुरुक्षुः इति आरुरुक्षुः अहं जिगमिषुः इत्युक्ते गन्तुं मम मनसि गन्तुम् इच्छा वर्तते बुभुक्षुः भोक्तुम् इच्छा वर्तते पिपासुः पातुम् इच्छा वर्तते एवमेव आरुरुक्षुः आरोढुम् इच्छा वर्तते इति आरुरुक्षुः आरुरुक्षोः इति षष्ठी एकवचनं आरुरुक्षोः मुनेः इति मुनिशब्दस्य षष्ठी एकवचनं किं मुनेः इति एवमेव आरुरुक्षोः मुनेः यः कश्चित् आरोढुम् इच्छति किम् आरोढुम् इच्छति ध्यानयोगम् आरोढुम् इच्छति अथवा ज्ञानयोगम् आरोढुम् इच्छति अत्र केचित् व्याख्याकारः ज्ञानयोगम् इत्यपि लिखितवन्तः तत्र किं कापि समस्या नास्ति कस्मात् कारणात् इत्युक्ते ध्यानयोगस्य अनन्तरमेव ज्ञाननिष्ठा खलु अतः ज्ञाननिष्ठा इति वा ध्याननिष्ठा इति वा ध्यानयोगः इति वा महान् भेदः नास्ति किम् आरुरुक्षोः इत्युक्ते ध्यानयोगम् आरुरुक्षोः मुनेः मुनिः इत्युक्ते मननात् मुनिः एतावत्पर्यन्तं सः मुनिः न जातः तथापि मुनिः इति तं प्रशंसति श्रीकृष्णः एतावत्पर्यन्तं कर्मयोगी एव यद्यपि सः कर्मयोगी तथापि श्रीकृष्णः तं प्रशंसति किं मुनिः इति प्रशंसति आरुरुक्षोः मुनेः कथं कस्मात् कारणात् इत्युक्ते अग्रे गत्वा मुनिः भविष्यति एव अत एव अग्रे गत्वा सः मुनिः भविष्यति एव इदानीं तु गौणमुनिः यथा गौणसिंहः सिंहो माणवकः सिंहो बालकः इति यदा वदामः तत्र गौणवृत्त्या सः सिंहः एवमेव गौणवृत्त्या अयं साधकः इदानीं गौणमुनिः इति एवम् आरुरुक्षोर्मुनेः योगम् आरुरुक्षोः इति अन्वयः योगम् आरुरुक्षोः इत्युक्ते ध्यानयोगम् आरुरुक्षोः अथवा ज्ञानयोगम् आरुरुक्षोः मुनेः अर्थात् साधकस्य अर्थात् कर्मयोगिनः कर्मयोगः कारणम् उच्यते कर्मयोगः अवश्यं करणीयः यः कश्चित् आत्मविषये चिन्तनं कर्तुम् इच्छति
आत्मविषये चिन्तनं करणीयं चेत् अस्माकं मनसि चित्तविक्षेपाः भवन्ति चेत् वयम् आत्मविषये किं कर्तुं शक्नुमः, विचारं किं कर्तुं शक्नुमः? अस्माकं मनसि अनेके लोकचिन्ताः सन्ति, लोकचिन्ताः सन्ति, कामनाः लोक विषयाणां विषये कामनाः भवन्ति चेत् तत्र सत्सङ्गे उपविश्य किम् अत्र आत्मविचारं कर्तुं शक्नुमः? अतः शनैश्चनैः किञ्चिदिव तानि सर्वाणि शनैश्चनैः तत्र न्यूनीकरणीयानि अथवा शिथिलीकरणीयानि. अत एव वेदान्तशास्त्रम् अर्थात् उपनिषद् इत्युक्ते शिथिलीकरणं. षड्ल धातोः अर्थः कः? विचरणगति अवसाधनेषु इति षड् धातोः अर्थः धातोः अर्थः कः खलु? अतः विचरणं वीकनिङ्ग् एवम् अस्माकं कामनाः यदि न्यूनीकृतानि शिथिलीकृतानि तनूकृतानि तदा किं भवति? तदा चित्तस्य किञ्चिदिव प्रशान्तिः शान्तस्थितिः भवति अथवा चित्तस्य समाधानं भवति. एवं योगम् आरुरुक्षोः ज्ञानयोगम् आरोढुम् इच्छा यस्य अस्ति, ज्ञानयोगम् आरोढुम् ज्ञानयोगं प्राप्तुम् अथवा ब्रह्मज्ञानं प्राप्तुं यस्य मनसि इच्छा वर्तते तस्य प्रथमं कारणं किं? प्राकरणम् इत्युक्ते साधनं. प्रथमं साधनं किम्? कर्मयोगः कारणं. कर्म कारणमुच्यते. कारणम् इत्युक्ते साधनमपि. कारणम् इत्युक्ते कर्मयोगः एव ध्यानयोगस्य कारणम् इत्युक्ते किम् अर्थः कः? अर्थः ध्यानयोगस्य साधनं भवति, ध्यानयोगं प्राप्तुं साधनं भवति इति. ध्यानयोगं प्राप्तुं कर्मयोगः साधनरूपेण अत्र वर्णितः इति. कस्मात् कारणात्? ईश्वरार्पणबुद्ध्या कर्माणि करोति, लोकसङ्ग्रहार्थं कर्माणि करोति, तस्य मनसि विक्षेपाः न भवन्ति. अत एव कर्मयोगः ध्यानयोगस्य कारणम् अथवा साधनं भवति. अनन्तरं किं? योगारूढस्य तस्यैव, अथवा अन्यत् पाठान्तरमपि वर्तते. पाठान्तरं किम् इत्युक्ते आरूढस्य तु तस्यैव इति. तस्यैव, तस्यैव इत्युक्ते तस्य एव. तस्य इत्युक्ते प्रथमवाक्ये ध्यानयोगम् आरूढुं यः यस्य मनसि इच्छा वर्तते तस्य तेन कर्मयोगः करणीयः इति उक्तं खलु. तस्यैव, यः पूर्वं कर्मयोगी आसीत्, यः पूर्वं कर्मयोगी आसीत् तस्यैव. यदि ध्यानयोगम् आरूढ स एव, यदि धर्मयोगं कर्म ध्यानयोगम् आरूढो भवति, यदा ध्यानयोगम् आरूढो भवति तदानीं किं तत्र साधनं तस्मिन् विषये? आरोहणे किं साधनं? ध्यानयोगस्य आरोहणे कर्मयोगः साधनम्. अनन्तरं च यदा आरूढो भवति, यथा ज्ञानयोगे अथवा ज्ञाननिष्ठायाम् आरूढो भवति, तस्य किं कारणम् इत्युक्ते शमः एव कारणम् इति वदति. कारणम् इत्युक्ते साधनम्. आरूढस्य तु तस्यैव, अथवा योगारूढस्य तस्यैव, शमः कारणम् उच्यते इति. तस्यैव, यः कश्चित् मनुष्यः पूर्वं कर्मयोगी आसीत् तस्यैव इति. यः पूर्वं कर्मी आसीत् तस्यैव ध्यानारोगम् आरूढस्य तस्यैव शमः कारणम् उच्यते. शमः इत्युक्ते सर्वकर्मभ्यो निवृत्तिः इति व्याख्याकारैः उक्तं. सर्वकर्मभ्यः इदानीं शङ्कराचार्याणां भाष्यं किञ्चित् पश्यामः. शङ्कराचार्याः किं लिखन्ति? शमः, उपशमः सर्वकर्मभ्यो निवृत्तिः इति वदन्ति. सर्वकर्मभ्यः निवृत्तिः इति वदन्ति. कर्मभ्यो निवृत्तिः कारणम्. कारणम् इत्युक्ते योगारूढस्य साधनम्. यदि योगारूढो भवितुम् इच्छति चेत् शमः, कर्मभ्यः शनैश्चनैः निवृत्तिः तत्र विहितः. तत्र आरूढस्य तु तस्यैव शमः कारणम् उच्यते. कर्मणां शमः कस्य कारणम्? ज्ञानयोगस्य कारणम्. ज्ञानयोगस्य कारणं शमः इति. शनैश्चनैः कर्मभ्यः निवृत्तिः, कर्मभ्यः निवर्तनं करोति सः. परन्तु अत्र किञ्चित् पूर्वश्लोक भगवद्गीतायाः सम्पूर्णः अर्थं सम्पूर्णां प्रणालीं वयं पश्यामः चेत् किं दृश्यते? यः कश्चित् परमार्थसन्यासी भवितुम् इच्छति सः सर्वाणि कर्माणि त्यक्त्वा परमार्थसन्यासी भवति. सन्यास आश्रमं स्वीकृत्य सन्यासी भवति. परन्तु ज्ञानिना अवश्यं सन्यासः स्वीकर्तव्यः इति नास्ति.
ज्ञानिन अवश्यं सन्यास आश्रमः स्वीकर्तव्यः इति नियमः नास्ति। अतः ज्ञानिविषये किं किं वक्तव्यं? यदि ज्ञानी भवति चेत्, यदि गृहस्थः ज्ञानी अस्ति, गृहस्थकर्माणि करोति, यः कश्चित् राजा जनकाश्वपतयः इति सर्वदा उदाहरणानि पश्यामः खलु वेदान्तशास्त्रे, यः यः यस्य कश्चित् यस्य कस्यचित् प्रारब्धकर्म भवति, प्रारब्धकर्मवशात् तेन प्रारब्धकर्मवशात् राज्यपालनम् इत्यादि कर्माणि करणीयानि एव भवन्ति। परन्तु तत्रापि किं किं कथं करोति? उदासीनो भूत्वा। एतत् कथं ज्ञायते इत्युक्ते, अस्माकं शङ्करानन्दव्याख्या इति वर्तते, शङ्करानन्दव्याख्यायाम् अत्र शङ्करानन्दमहाशयाः लिखन्ति किम् इत्युक्ते, अनुसज्यते कर्तृ, अत्र पठामि, भोक्तृ भोजन भोज्येषु कर्तृ कारणकार्येषु च मिथ्यात्व न न एवं न अहं भुञ्जे अहं करोमि। अहं भुञ्जे इत्युक्ते भोक्तृत्व भावना, अहं करोमि इत्युक्ते कर्तृत्व भावन, भुञ्जेऽहं करोमि इति भोक्तृ कर्तृ तादात्म्य दादात्म्य आपत्तिः तां न करोति, तादात्म्य आपत्तिं न करोति इति। किन्तु असङ्गः उदासीनत्वेन सर्वत्र साक्षीभूतः तिष्ठति, उदासीनो भूत्वा। उदासीनवत् इति उत् आसीनः इत्युक्ते कर्माणि करोति एव, परन्तु तेषु कर्मसु सङ्गः न भवति। अहं करोमि, अहं कर्मफलं भुञ्जे इति भोक्तृत्वबुद्धिः वा कर्तृत्वबुद्धिः वा न भवति इति शङ्करानन्दमहाशयः, शङ्करानन्द इत्युक्ते विद्यारण्य स्वामिनः गुरुः, विद्यारण्यस्वामिनः गुरुः शङ्करानन्दः इति। शङ्करानन्दव्याख्या अपि अतीवप्रसिद्धा व्याख्या। अत्र शङ्कराचार्यैः यदुक्तं तत्र तेन विरोधः नास्ति, विरोधः इति न, किञ्चिदिव शङ्कराचार्याः परमार्थसन्यासिविषये उक्तवन्तः। परन्तु अत्र ज्ञानिविषये, ज्ञानी ज्ञानिना अवश्यं सन्यासिना भवितव्यम् इति नास्ति, ज्ञानी अवश्यं सन्यासी भवेत् इति नियमः नास्ति। ज्ञानी कदाचित् सन्यासी भवेत्, कदाचित् सन्यासी न भवेत्, कदाचित् राज्यपालनमपि करिष्यति, एवं वर्तते। आरूढस्य तु तस्यैव शमः कारणमुच्यते। शमः इत्युक्ते सर्वकर्मभ्यः निवृत्तिः। अत्र सर्वकर्मभ्यः निवृत्तिः इत्युक्ते कर्माणि सम्पूर्णतया त्यजति इति यद्यपि अर्थः वर्तते, तथापि तत्र सन्दर्भानुसारेण, यः कश्चित् राजा भवति, सन्दर्भानुसारेण किम् अवगन्तव्यम् इत्युक्ते, अत्र असङ्ग उदासीनत्वेन सर्वत्र साक्षिभूतः तिष्ठति, साक्षिभूतः सर्वत्र उदासीनवत् आसीनः, उदासीनवदासीनः इति पूर्वस्मिन् पूर्वश्लोकेषु दृष्टमपि अस्माभिः। अतः उदासीनवत् असङ्गो भूत्वा कर्मसु सङ्गं त्यक्त्वा करोति इति, कर्मसु सङ्गं त्यक्त्वा करोति, न केवलं कर्मफले सङ्गं त्यक्त्वा, परन्तु कर्मसु अपि सङ्गं त्यक्त्वा करोति इति। सप्ताः कर्मण्यविद्वांसो इति श्लोकः सर्वदा स्मरणीयः अस्माभिः। कुर्याद् विद्वांस् तथा असक्तः चिकीर्षुर्लोकसङ्ग्रहम् इति वाक्यं वर्तते खलु, तत् वाक्यं सर्वदा अस्माकं मनसि स्थातव्यम्। अनन्तरश्लोकं पठतु श्रीनिवास, यदा हि नेन्द्रियार्थेषु। तथैव यदा हि नेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। तत्र विषयः कः इत्युक्ते, योगारूढः तदा उच्यते, तदा योगारूढः उच्यते इति उक्तं खलु, तदा योगारूढः उच्यते इति ज्ञातव्यम्। योगारूढः कदा भवति? अयं योगारूढः इति एकं साधकं निर्दिश्य कथं वक्तुं शक्नुमः, अयं योगारूढः इदानीम् इति, कथं योगारूढः अयं जातः इति वक्तुं तत्र लक्षणानि कानि, कानि लक्षणानि तत्र तस्मिन् भवन्ति इति। कथं श्लोकं पश्यामः, श्लोकस्य पदविभागं, यदा हि न इन्द्रियार्थेषु, नेन्द्रियार्थेषु न इन्द्रियार्थेषु न कर्मसु अनुषज्यते सर्वसङ्कल्पसन्न्यासी इति एकमेव पदं, योगारूढः तदा उच्यते। सम्पूर्णं श्लोकं, सम्पूर्णश्लोकः एकमेव वाक्यं, यदा
यदा इन्द्रियार्थेषु कर्मसु न अनुसज्जते अनुषङ्गः सङ्गः सङ्गः अनु प्लस् सङ्गः अनुषङ्गः भवति अनु प्लस् सङ्गः अनुषङ्गः इति अनुषङ्गः इत्युक्ते आसक्तिः शङ्कराचार्यः कर्तव्यताबुद्धिः इति लिखन्ति कर्तव्यताबुद्धिः इति अनुषङ्गः इत्युक्ते आसक्तिः आसक्तिं न करोति इति न कर्मसु अनुसज्जते तदा यदा सर्वसङ्कल्पसन्न्यासी अपि भवति सर्वेषां सङ्कल्पानां सन्न्यसितुं शीलम् अस्य इति सर्वसङ्कल्पसन्न्यासी इति सन्न्यासी इति शब्दे प्रातिपदिकशब्दः कः प्रातिपदिकसन्न्यासिन् इति भवति खलु अतः सन्न्यासिन् इति णिनि णिनि इत्युक्ते शीलं सूचयति तस्य शीलम् एवमस्ति तस्य शीलम् एवमस्ति किं सन्न्यसितुं शीलम् इट् इस् इस् नेचर् टु रिनौन्स् इति नेचर् टु रिनौन्स् इति वदामः खलु इट् इस् नेचर् टु डू सो इति तत् तद्विषये ताच्छील्ये णिनिः इति एकं सूत्रं वर्तते खलु अत्र सर्वसङ्कल्पसन्न्यासी सर्वेषां सङ्कल्पानां सन्न्यसितुं शीलम् अस्य अस्ति इति सर्वसङ्कल्पसन्न्यासी इति तदा योगारूढः इति उच्यते इति सम्पूर्णम् एकमेव वाक्यम् इन्द्रियार्थेषु यदा इन्द्रियार्थेषु कर्मसु च न अनुषज्यते इति मुख्यविषयः यदा अत्र लक्षणानि कानि योगारूढस्य लक्षणानि कानि इत्युक्ते यदा इन्द्रियार्थेषु इन्द्रियाणाम् अर्थः अर्थात् शब्द स्पर्श रूप विषय इत्यादयः कुत्रचित् सुन्दरं नाट्यं वर्तते कुत्रचित् अन्यत् किञ्चित् खाद्यं वर्तते किञ्चित् अन्यत्र किञ्चित् पानं वर्तते एतादृशेषु विषयेषु किं यदा तत्र इन्द्रियार्थेषु आसक्तिः न भवति एवमेव न तु कर्मसु अपि कर्मसु इत्युक्ते शास्त्रीयकर्मसु शास्त्रीयकर्मसु लौकिककर्मसु अपि शास्त्रीयकर्मसु सर्वेषु कर्मसु अपि सर्वेषु कर्मसु अपि यद्यपि कर्माणि करोति कर्माणि सम्पूर्णतया न त्यजति इदानीमेव मया शङ्करानन्दमहाशयस्य व्याख्यातः वाक्यं पठितम् इदानीम् एवं कर्माणि त्यजति इति न कर्माणि करोति वा परमार्थसन्न्यासी चेत् कर्माणि त्यजति अपि एवं कर्मसु न अनुषज्यते अनुषङ्गः इत्युक्ते कर्तव्यताबुद्धिः इति शङ्कराचार्याणां भाष्य सङ्गः सङ्गः सज्जते इति शब्दः वर्तते खलु सङ्गः सज्जते सक्तिं करोति अनुषङ्गः अनुषज्यते इति आसक्तिं करोति आसक्तो भवति इत्येवं यदा कर्मसु विषयेषु शब्दादिविषयेषु कर्मसु यदि विषयाः साधनीयाः चेत् किं करणीयम् कर्माणि करणीयानि भवन्ति खलु कर्म एव साधनं विषयान् प्राप्तुं कर्म एव साधनं यदि अहं यज्ञं करोमि तदा स्वर्गं प्राप्स्यामि इहलोक परलोक विषयाः सन्ति खलु इह लोकविषयाः इत्युक्ते अस्मिन् लोके यत्किञ्चित् साधितव्यं यज्ञरूपेण वा दानरूपेण वा यत्किञ्चित् कृत्वा अहं पुण्यं सम्पादयामि किमपि लाभम् अत्रैव पश्यामि अथवा अमुत्र इत्युक्ते परलोकविषये स्वर्गलोकं गन्तव्यम् अथवा अनदर् लोक अन्यत् अन्यः लोकः गन्तव्यः अन्यः लोकः गोलोकः वा कश्चित् अन्यः लोकः वा प्राप्तव्यः चेत् कर्म करणीयं भवति एवं कर्मसु अनुषङ्गः न भवति एव कर्मसु अनुषङ्गः न भवति एव अयं सर्वसङ्कल्पसन्न्यासी सर्व इत्युक्ते इह अमुत्र फलदायिनः कर्माणि सर्वाण्यपि इह अमुत्र इह फलम् इत्युक्ते अस्मिन् लोके फलं यदा अहं यदि यज्ञं करोमि पुत्रकामेष्ठि इति उदाहरणतया स्वीकरोतु पुत्रप्राप्तिः अथवा धनप्राप्तिः अथवा राज्यप्राप्तिः इदानीन्तनकाले अस्माकं चीफ् मिनिस्टर् इत्यादिजनाः राजश्यामलयागं यागः इति कमपि यागं कुर्वन्ति राजश्यामलयागः इत्युक्ते सः राज्ये तिष्ठति तस्य पुत्रः राज्ये तिष्ठति तत्र तस्य पौत्रः अपि राज्ये तिष्ठति इत्येवम् अस्माकं वंशे एव अस्माकं वंशः एव राज्यस्य पालनं करणीयमिति राजश्यामलयागः इति कुत्रचित् त्यागः वर्तते वा न वा न जानामि परन्तु सोपि कर्म कुर्वन्ति अत्र तादृशं कर्म इह फलदायकं कर्म अमुत्र फलदायकं कर्म इत्युक्ते किम् अन्यत् किमपि यज्ञं करोमि स्वर्गकामो यजेत इति कमपि यज्ञं करोमि कृत्वा यज्ञं कृत्वा तत्र मम कृते तत्र इन्द्रः कमपि यानं प्रेषयिष्यति अन्तिमसमये यानम् आरुह्य अहं तत्र गमिष्यामि इति अमुत्र फलविषये काङ्क्षा भवति
परन्तु अत्र अस्मिन् विषये अस्य योगिनः विषये सर्व अयं योगी सर्वसङ्कल्पसन्न्यासी भवति सर्वेषां सङ्कल्पानां इह अमुत्र फलदायिनां कर्मणां सर्वेषामपि तत्र सङ्कल्पाः अपि न भवन्ति. सङ्कल्पः इत्युक्ते समीचीनत्वबुद्धिः शोभनाध्यासः इति उक्तं खलु बहुवारम् उक्तं मया. शोभनाध्यासः इति शब्दः मधुसूदनसरस्वत्याः व्याख्यायां दृश्यते. एवमेव समीचीनत्वबुद्धिः इति सामान्यतया सर्वैरपि प्रयुक्तः. एवं सर्वसङ्कल्पसन्न्यासी योगारूढः तदा उच्यते. योगारूढः तदा उच्यते. तत्रापि सर्वसङ्कल्पसन्न्यासी इति शब्दस्य शङ्कराचार्याणां व्याख्या एवमस्ति. एवं सर्वसङ्कल्पसन्न्यासी इति शब्दस्य सर्वांश्च कामान् सर्वाणि च कर्माणि सन्न्यस्य इति सन्न्यसेत् इति अर्थः इति लिखन्ति. सन्न्यसेत् इति सर्वाणि कर्माणि सर्वांश्च कामान् सर्वाणि च कर्माणि सन्न्यसेत् इति वदन्ति. अत्र कर्मणां सन्न्यासः इत्युक्ते कथं स्वीकर्तव्यम् इत्युक्ते यदा अस्माभिः शङ्करानन्दव्याख्यायां दृष्टः कर्मणां सन्न्यास इत्युक्ते कर्मसु अनुषङ्गः न भवति. कर्माणि प्रायः भवन्ति. यदि प्रारब्धवशात् कर्माणि करणीयानि चेत् कर्माणि करोति एव. परन्तु उदासीनवत् उदासीनवत् साक्षिवत् साक्षी साक्षी भूत्वा कर्माणि करोति इत्येवम् अस्माभिः अवगन्तव्यम्. अत्र प्रश्नः योगारूढः भवति चेत् तस्य विषये कर्माणि भवन्ति वा न वा इति प्रश्नः. यदि सर्वे जनाः कर्माणि त्यजन्ति चेत् लोके लोकस्य लोकव्यवहारः कथं भवेत्? अतः सर्वे जनाः कर्माणि न त्यजेयुः इति. सर्वैः जनैः बहुभिः जनैः कर्माणि करणीयानि एव. केचन जनाः एव परमार्थसन्न्यासं स्वीकृत्य आश्रमेषु वा तत्र वसन्ति. परन्तु बहवः जनाः कर्माणि त्यक्त्वा आश्रमान् प्रति गच्छन्ति. तदा तेषां पालनं कथं भवति? एवमेव कथं लोकव्यवहारः कथं भवति? उत्तमाः जनाः अपि यदि कार्यं कुर्युः तदानीमेव लोकस्य व्यवहारः सम्यक् भवति खलु. एवं सर्वसङ्कल्पसन्न्यासी योगारूढः तदा उच्यते. योगारूढः इत्युक्ते योगं प्राप्तवान् इति. योगम् आरूढः अश्वारूढः गजारूढः इत्युक्ते गजम् आरूढवान् अश्वम् आरूढवान् पर्वतम् आरूढवान्. योगारूढः इत्युक्ते योगम् आरूढवान् इत्युक्ते योगं प्राप्तवान् इति. योगारूढमिति योगं प्राप्तवान् ध्यानयोगं सम्यक् प्राप्तवान्. यद्यपि सः कर्माणि करोति तथापि तस्य मनसि प्रशान्तता वर्तते. कर्मभिः न कदापि विचलितो भवति न कदापि सञ्चालितो भवति न कदापि क्षुभितो भवति. एवं सः तस्य मनसि चित्तस्य समाधानं वर्तते. एवं परन्तु कश्चित् अन्यः कर्माणि सम्पूर्णरूपेण त्यजति. केचन जनाः कर्माणि त्यजन्ति, केचन न त्यजन्ति, कर्माणि कुर्वन्ति एव इति अत्र विषयः अस्माभिः ज्ञातव्यः. सर्वसङ्कल्पसन्न्यासी योगारूढः तदा उच्यते. तत्र शङ्कराचार्याणां भाष्ये अन्यत्र च अस्माकं श्रुतिभ्यः स्मृतिभ्यः कानिचन वाक्यानि अत्र उट्टङ्कितानि. अहं तानि सर्वाणि न पठामि. उदाहरणतया मनुस्मृतौ एवं वर्तते, सङ्कल्पमूलः कामो वै सङ्कल्पमूलः कामः. यदि यदा अस्माकं मनसि सङ्कल्पः जायते तदानीमेव कामना जायते. सङ्कल्पानाम् उत्पादनं कः करोति? अड्वर्टैस्मेण्ट्स् जनाः कुर्वन्ति. अड्वर्टैस्मेण्ट् प्रपञ्चे ये जनाः कुर्वन्ति मनुष्याणां मनसि सङ्कल्पान् उत्पादयन्ति, सङ्कल्पाः उत्पादयन्ति. सङ्कल्पः यदा जायते तदा कामः जायते. कस्मिंश्चित् विषये ओ इदं प्राप्तव्यम्, इदम् उत्तमम्, अयम् उत्तमः विषयः, अथवा इदम् उत्तमं वस्तु इति यदा मम मनसि सङ्कल्पः जायते. सङ्कल्पानाम् उत्पादनम् अड्वर्टैस्मेण्ट् जनैः क्रियते, सर्वदा क्रियते. यदा वयं टीवी उद्घाटनं कुर्मः तदा तत्र अनेके सङ्कल्पाः उत्पादिताः भवन्ति अस्माकं मनसि तान् सर्वान् दृष्ट्वा. एवं भवति खलु. अतः सङ्कल्पमूलः कामः इति मनुस्मृतौ वर्तते. अनन्तरञ्च महाभारतादपि एकं वाक्यम् उट्टङ्कयन्ति, काम जानामि ते मूलं
संकल्पात किल जायसे इति महाभारतस्य शान्तिपर्वे वर्तते। संकल्पादेव हे काम इति कामस्य संबोधनम्। हे काम त्वां तव तव स्वभावम् अहं जानामि, संकल्पादेव त्वं जायसे, अथ एव न त्वां संकल्पयिष्यामि, अहं संकल्पनमेव न करोमि, अहम् अड्वर्टैस्मेण्ट् एव न पश्यामि, अड्वर्टैस्मेण्ट् एव न पश्यामि, अमेज़ान् मध्ये गूगल् अपि न करिष्यामि। यदि अहं करिष्यामि, गूगल् करिष्यामि चेदेव तत्र सङ्कल्पाः भवन्ति, यदि अड्वर्टैस्मेण्ट् न पश्यामि चेत् सङ्कल्पनमेव न भवति, कामनाः न भवन्ति इति अत्र न त्वां सङ्कल्पयिष्यामि तेन मे न भविष्यसि इत्येवं सर्वकर्मसन्यासविषये अत्र शङ्कराचार्यैः उक्तम्। अन्यैः व्याख्याकारैः अपि एवमेव उक्तमस्ति। इदानीं वयं तत्र स्थापयामः। श्लोकस्य अर्थः अवगतः इति मन्ये। यदा कः एकः साधकः कस्मिन् समये योगारूढः इति वक्तुं शक्नुमः इति अत्र प्रश्नः। यदा इन्द्रियार्थेषु कर्मसु च अनुषङ्गः न भवति, आसक्तिः न भवति, मया तत्र यात्रा करणीय, पुण्यक्षेत्रं दर्शनीयम्, अन्यत् किमपि कार्यं करणीयम् इति मम मनसि काङ्क्षा भवति चेत्, सङ्कल्पाः भवन्ति चेत् योगारूढः नास्मि। यदा एता कामनाः सर्वाः अपि न्यूनीभूताः अथवा तनूकृताः अथवा शिथिलीभूताः तदानीम् अहं योगारूढः इत्येवं तत्र विषयः ज्ञातव्यः। अत्र प्रश्नाः सन्ति वा? धन्यवादाः आचार्य, प्रश्नाः न सन्ति। तर्हि अत्र विरमामः। हरिः ओं तत्सत्।